श्रीमहालक्ष्मीस्तोत्रं सर्वसौभाग्यरूपात्वं सर्वसम्पत्स्वरूपिणी सर्वकल्याणरूपत्वं महालक्ष्मीनमोऽस्तु ते जनस्त्रीस्वं वनश्री मङ्गलश्री स्वभावतः ब्रह्मश्रीश्च हि मोक्षश्री महालक्ष्मीनमोऽस्तु ते शान्तिस्तुष्टिस्तथा पुष्टि मेधाकीर्तिश्च सम्मतिः दैवीसम्पत्स्वरूपात्वं महालक्ष्मी नमोस्तु ते मोक्षसाधनसम्पत्ति आयुरारोग्यसंस्कृतिः सर्वैश्वर्यस्वरूपा त्वं महालक्ष्मी नमोऽस्तु ते भक्तियोगब्रह्मनिष्ठा त्वमैवैखाखिलेश्वरी तथैव ब्रह्मरूपा च महालक्ष्मी नमोऽस्तु ते सच्चिदानन्दरूपा त्वं जगन्माता जगत्पिता विष्णुब्रह्ममहे शास्त्वं महालक्ष्मी नमोऽस्तु ते यतो हि जायते विश्वं यतश्च परिपाल्यते यस्मिन् संलीयते ह्यन्ते महालक्ष्मीनमोऽस्तु ते यच्च किञ्चित् सुष्ठुं जातुं यच्च किञ्चित् शुभं सुखं तदैवैकात्मरूपेण महालक्ष्मी नमोऽस्तु ते वेदस्मृतिः सदाचार आत्मतुष्टिर्गुरो कृपा सर्वोपास्यस्वरूपा त्वं महालक्ष्मी नमोऽस्तु ते वशमेवाद्वयं ब्रह्म नित्यानन्दैकमात्रतः भेदबुद्धिमुपास्यैवं महालक्ष्मी नमोऽस्तु ते यदक्षरपदभ्रष्टं मात्राहीनञ्च यद्भवेत् ತತ್ಸರ್ವ ಕ್ಷಮ್ಯತಾ ದೇವಿ ಮಹಾಲಕ್ಷ್ಮೀ ನಮೋಸ್ತುತೆ ಭಗವಾನ್ ಶ್ರೀ ಶ್ರೀಧರ ಸ್ವಾಮೀಜಿ ವಿರಚಿತ ಮಹಾಲಕ್ಷ್ಮೀ ಸ್ತೋತ್ರ ತಮಗೆಲ್ಲ ಇಷ್ಟ ಆದರೆ ಲೈಕ್ ಮಾಡಿ ಮತ್ತು ಈ ಚಾನೆಲ್ನ ಸಬ್ಸ್ಕ್ರೈಬ್ ಮಾಡೋದನ್ನು ಮರಿಬೇಡಿ ಧನ್ಯವಾದಗಳು